इधर कितने साल पहले ये సో समथिंग 5000 ईयर से भी ज्यादा। సో 5000 సంవత్సరాల క్రితము ఇక్కడే సూత మహాముని సత్యనారాయణ వ్రతాన్ని వ్యాస భగవాన్ నుంచి తెలుసుకుని ప్రజలకి అందరికీ చెప్పడం జరిగింది, శిష్య బృందానికి. సూత మహాముని చెప్పిన శౌనకాది మహాముని. సూత మహాముని శౌనకాది మహామునులకు చెప్పారు. ఇక్కడే సూత మహాముని 108 విష్ణు శాలిగ్రామాల్ని ఇక్కడే ఉంచారు. సో ఇక్కడ ఈ విష్ణు శాలిగ్రామాలు మనం ఏవైతే చూస్తున్నామో, సో వీటికి రోజు నిత్యము అభిషేకము, పూజ ఇవన్నీ జరుగుతుంది. ఇది 108 విష్ణు శాలిగ్రామాలు ఇక్కడే మనం చూస్తున్నాము. ఇది సౌత మహాముని ధ్యానం చేసి ఇక్కడే భాగవతాన్ని కొన్ని వందల సంవత్సరాల పాటు ఇక్కడ చెప్పారు. కథ వ్రతపదారణ ఇవన్నీ చెప్పారు. ఇక్కడే అష్టాదశ పురాణాలు ఇక్కడే పుట్టాయి. సో ఇది నైమిషారణ్యంలో ఉంది. इस प्लेस पे आप सब आज दर्शन की भावना से नैमिषारण आए। ये प्लेस श्री सूत महर्षि टेम्पल के नाम से संसार में जाना जाता है। सत्यनारायण स्वामी व्रत पूजा का स्टार्टिंग प्लेस के नाम से भी ये स्थान जाना जाता है। इसलिए सर्वप्रथम भगवान को नमस्कार करो, प्रेम से बोलिए श्री सूत महामुनि की जय, श्री रमा सहित सत्यनारायण स्वामी की जय, नैमिषारण्य धाम की जय। अभी आप लोग दर्शन कीजिए। सामने में राधा कृष्णा बलराम जी का दर्शन है। राधा कृष्ण और बलराम दर्शनम। 108 विष्णु शालग्राम दर्शन है, जो कि टाइम ऑफ सूत महर्षि, सूत महर्षि द्वारा पूजित है। डेली अभिषेकम, अर्चना, विष्णु सहस्त्र नाम होता। जो राइट हैंड साइड, आपके राइट हैंड साइड में सूत महर्षि दर्शन है। इधर ही विराजित होकर के सूत महर्षि जी ने शौनकादि 88,000 ऋषि मुनियों को अष्टादश पुराण, छह शास्त्र, भागवतम को स्पीच किया। 1000 ईयर तक भी continue. And in the proof Srimad Bhagavatam, first skanda, first lesson, fourth shloka, నైమిషే అనిమిష క్షేత్రే దిశా శౌనకాదయ శత్రం స్వర్గాయ లోకాయ సహస్రం శమమాష. And Satyanarayana Swami Vrata Puja here is the starting place. Prithvi is first time doing for Satyanarayana Vratam. Sut Maharshi and Saunakadi Mahamuni at this place. In the proof Satyanarayana Swami Vrata Puja in first shloka, Sri Suta Uvacha एकदा नैमिषारण्ये ऋष्या शौनकादय प्रपृक्षर्मुनयः सर्वे सूतं।